CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 85 अष्टमः पाठः। पश्यत कोणमैशान्यं भारतस्य मनोहरम्। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानाय स्कैन् कर्तुं शक्नुवन्ति। अरुणाचलप्रदेशः, असमः, मणिपुरं, मेघालयः, मिजोरमः, नागालैण्डं, त्रिपुरा एवञ्च सिक्किमः इत्येतानि 8 राज्यानि देशस्य पूर्वोत्तरभागे स्थितानि। एतानि राज्यानि भारतस्य केवलं स्थानविशेषत्वेन न, अपि तु सांस्कृतिक ऐतिहासिकविविधतायाः कारणेन विशेषमहत्त्वं वहन्ति। येषां प्रदेशानां प्राकृतिकसौन्दर्यं, समुदायानां विविधता, भौगोलिकपर्यावरणीयवैचित्र्यं च देशस्य अन्येभ्यः भागेभ्यः पृथक् अस्ति। पर्वतैः, नदीभिः च सुशोभितानि एतानि राज्यानि पूर्वहिमाचलश्रेणीषु पत्काई नागपर्वतप्रदेशे च स्थितानि। एतेषु बराक् ब्रह्मपुत्रादि नद्यः प्रवहन्ति। एवञ्च पर्वतश्रेण्यः, पीठस्थलानि, निम्नपर्वताः, उपत्यकाः च अस्मिन् भूभागे भूवैविध्यं धारयन्ति। प्राकृतिकसम्पदादिभिः समृद्धः अयं प्रदेशः पूर्वदक्षिणपूर्व एशियायाः द्वारमस्ति। तानि राज्यानि अष्टभ्रातृभगिन्यः इति नाम्ना प्रसिद्धानि सन्ति। तानि एव अष्टभगिन्यः अथवा सप्तभगिन्यः एकभ्राता च इति कथ्यते। अत्र पृष्ठे चित्राणि सन्ति। अत्र भारतमानचित्रे अष्टभगिनीः गोलकाररूपेण चिह्नितम् अस्ति। अत्र पारम्परिकवेशभूषायाम् एकः पुरुषः तथा एका महिला अपि अस्ति। दक्षिणभागे चायपत्रं स्वपृष्ठे स्थिते पात्रे स्थापयन्ती एका महिला अस्ति। तथा च तस्य पृष्ठे भगवान् बुद्धस्य प्रतिमूर्तिः सम्यक् रूपेण अस्ति। पृष्ठसङ्ख्या 86। अत्र एका अध्यापिका स्वछात्राभिः सह वार्तालापं कुर्वती अस्ति। अध्यापिका वदति, सुप्रभातं छात्राः। छात्राः वदन्ति, सुप्रभातम् आचार्ये। अध्यापिका पुनः वदति, शुभाशयाः, अद्य किं पठनीयम्? छात्राः वदन्ति, वयं सर्वे स्वदेशस्य राज्यानां विषये ज्ञातुमिच्छामः। अध्यापिका, शोभनं, वदत, अस्माकं देशे कति राज्यानि सन्ति? स्वर, महोदये, मम भगिनी कथयति यत् अस्माकं देशे 28 राज्यानि सन्ति इति। एतद् अतिरिच्य 8 केन्द्रशासितप्रदेशाः अपि सन्ति। अध्यापिका, शोभनं स्वरे, सम्यक् जानाति तव भगिनी। भवतु, अपि यूयं जानीथ यत् एतेषु राज्येषु 8 राज्यानाम् एकः समवायो अस्ति, यः सप्तभगिन्यः एकभ्राता च इति नाम्ना प्रथितः अस्ति। सर्वे छात्राः परस्परं साश्चर्यं पश्यन्तः, सप्तभगिन्यः एकभ्राता च? श्रीशः, इमानि राज्यानि सप्तभगिन्यः एकभ्राता च इति किमर्थं कथ्यन्ते? अध्यापिका, प्रयोगो अयं प्रतीकात्मको वर्तते। कदाचित् सामाजिक-सांस्कृतिकपरिदृश्यानां साम्यात् भौगोलिकवैशिष्ट्यात् च इमानि उक्तोपाधिना प्रथितानि। सर्वे छात्राः, अहो, अत्यन्तं सुखकरी वार्ता। श्रावयतु तावत् यत् कानि तानि राज्यानि सन्ति। अध्यापिका, अद्वयं मत्त्रयं चैव न त्रियुतं तथा द्वयं सप्तराज्यसमूहोऽयं भगिनीसप्तकं मतं। तेन युक्तो लघुभ्रातः सिक्किमः इति विश्रुतः। पश्यत कोणमैशान्यं भारतस्य मनोहरम्। इत्थं भ्राता सिक्किमेन सह भगिनीसप्तके इमानि राज्यानि सन्ति। अरुणाचलप्रदेशः, असमः, मणिपुरं,
मिजोरमः, मेघालयः, नागालैण्डं, त्रिपुरा चेति। यद्यपि क्षेत्रपरिमाणैः इमानि लघूनि वर्तन्ते, तथापि गुणगौरवदृष्ट्या बृहत्तराणि प्रतीयन्ते। पृष्ठे चित्राणि अपि सन्ति। अत्र जनाः पारम्परिकवेशभूषायां सन्ति, तथा च विविधगतिविधिषु निमग्नाः सन्ति। अधः एकं चित्रमस्ति। अरण्ये कश्चन एकचरः विहरन् अस्ति, तथा च अपरत्र एकं भवनमपि अस्ति। पृष्ठसङ्ख्या 87। इत्थं भ्राता सिक्किमेन सह भगिनी सप्तके इमानि राज्यानि सन्ति: अरुणाचलप्रदेशः, असमः, मणिपुरं, मिजोरमः, मेघालयः, नागालैण्डं, त्रिपुरा चेति। यद्यपि क्षेत्रपरिमाणैः इमानि लघूनि वर्तन्ते, तथापि गुणगौरवदृष्ट्या बृहत्तराणि प्रतीयन्ते। सर्वे छात्राः कथं मान्ये? अध्यापिका: भ्रात्रा सह इमाः सप्तभगिन्यः स्वीये प्राचीनेतिहासे प्रायः स्वाधीनाः एव दृष्टाः। न केनापि शासकेन इमाः स्वायत्तीकृताः। विविधसंस्कृतिविशिष्टायां भारतभूमौ एतासां भ्रातृभगिनीनां संस्कृतिः महत्त्वाधायिनी वर्तन्ते। स्वरा: अन्यत् किमपि वैशिष्ट्यम् अस्ति एतासाम्? अध्यापिकाः: नूनमस्ति एव। पर्वत, वृक्ष, पुष्पप्रभृतिभिः प्राकृतिकसम्पद्भिः सुसमृद्धानि सन्ति इमानि राज्यानि। भारतवृक्षे पुष्पस्तवकसदृशानि विराजन्ते एतानि। अस्ति तावदेतेषां विषये किञ्चित् वैशिष्ट्यम् अपि कथनीयम्। सावहितमनसा शृणुत। जनजातिबहुलप्रदेशोऽयं। गारो, खासी, नागा, मिजो, लेप्चा प्रभृतयः बहवः जनजातीयाः अत्र निवसन्ति। शरीरेण ऊर्जास्विनः एतत् प्रादेशिकाः बहुभाषिभिः समन्विताः, पर्वपरम्पराभिः परिपूरिताः, स्वलीलया कलासु च निष्णाताः सन्ति। मालती: महोदये, तत्र तु वंशवृक्षाणि वनानि अपि प्राप्यन्ते? अध्यापिका: आम्, प्रदेशेऽस्मिन् हस्तलिप्यानां बाहुल्यं वर्तते। अवस्त्राभूषणेभ्यः गृहनिर्माणपर्यन्तं प्रायः वंशवृक्षनिर्मितानां वस्तूनाम् उपयोगः क्रियते। यतोहि अत्र वंशवृक्षाणां प्राचुर्यं विद्यते। साम्प्रतं वंशोद्योगोऽयम् अन्ताराष्ट्रियख्यातिम् अवाप्तोऽस्ति। पृष्ठे चित्राणि अपि सन्ति। उपरि मन्दिरस्य एकं द्वारमस्ति। मध्ये कश्चन पुरुषः पारम्परिकवेशभूषायां स्वपारम्परिक अभिनयं कुर्वन्नस्ति। तथा च अधः एका महिला तथा च एकः पुरुषः नृत्यं कुर्वन्तौ स्तः। अभिनवः भ्रातृभगिनीप्रदेशोऽयं बह्वाकर्षकः इति प्रतीयते। मृदुलः: मान्ये, किं भ्रमणाय भ्रातृभगिनीप्रदेशोऽयं समीचीनः? सर्वे छात्राः कोष्ठके उच्चैः: महोदये, आगामिनि अवकाशे वयं तत्रैव गन्तुमिच्छामः। स्वरा: आचार्ये, भवती अपि अस्माभिः सार्धं चलतु किल? अध्यापिका: रोचते मेयं विचारः। एतानि राज्यानि तु भ्रमणार्थं स्वर्गसदृशानि सन्ति, अतः अवश्यं चलामः। पृष्ठसङ्ख्या 88। वयं शब्दार्थान् जानीमः। अत्र पञ्चकोष्ठाः सन्ति। प्रथमे शब्दः, द्वितीये अर्थः, तृतीये हिन्दी, चतुर्थे इंग्लिश्, पञ्चमे मातृभाषया अर्थं लिखत इति अस्ति। सर्वादौ शब्दः स्वदेशस्य, अर्थः निजराष्ट्रस्य, हिंदी अपने देश का, इंग्लिश ऑफ आवर कंट्री। मातृभाषायां लिखन्तु। शब्दः वैचित्र्यम्, अर्थः विशिष्टस्वरूपं, हिंदी विचित्रता, इंग्लिश यूनिक्नेस। स्वमातृभाषायां लिखन्तु। शब्दः प्रवहन्ति, अर्थः प्रकर्षेण प्रवहन्ति, हिंदी बहती है, इंग्लिश फ्लोज। स्वमातृभाषायां लिखन्तु अग्रे। शब्दः भूवैविध्यम्, अर्थः भूमेः विविधता, हिंदी भूमि की विविधता, इंग्लिश लैंड डाइवर्सिटी।
स्वमातृभाषायां लिखन्तु। शब्दः पीठस्थलानि, अर्थः खण्डस्थलानि, हिन्दी पठारः, इंग्लिश प्लाटो, स्वमातृभाषायां लिखन्तु। शब्दः जानीथ, अर्थः अवगच्छथ, हिंदी जानते हैं, इंग्लिश यू ऑल कोष्ठके, नो। ईशान्यम, अर्थः पूर्वोत्तर दिशा, हिंदी पूर्वोत्तर दिशा, इंग्लिश नॉर्थ ईस्ट कॉर्नर, स्वमातृभाषायां लिखन्तु। शब्दः ज्ञातुम, अर्थः वेदितुम, हिंदी जानने के लिए, इंग्लिश टू नो, स्वमातृभाषायां लिखन्तु। शब्दः भागेभ्यः, अर्थः खंडेभ्यः, हिंदी भागों से, इंग्लिश फॉर्म पार्ट्स, स्वमातृभाषायां लिखन्तु। शब्दः समवायः, अर्थः समाहारः, हिंदी समूहः, इंग्लिश कॉम्बिनेशन, स्वमातृभाषायां लिखन्तु। शब्दः केन्द्रशासितप्रदेशाः, अर्थः प्रत्यक्षं केन्द्रशासनाधीनाः प्रदेशाः, हिंदी केन्द्रद्वारा शासित प्रदेश, इंग्लिश यूनियन टेरिटरी, स्वमातृभाषायां लिखन्तु। शब्दः अतिरिच्य, अर्थः अतिरिक्तभावेन, हिंदी इसके अतिरिक्त, इंग्लिश बेसाइड्स, स्वमातृभाषायां लिखन्तु। शब्दः प्रथितः, अर्थः प्रख्यातः, हिन्द्यां प्रसिद्धः, आंग्ले फेमस, स्वमातृभाषायां लिखन्तु। शब्दः प्रतीकात्मकः, अर्थः सांकेतिकः, हिन्द्यां प्रतीकात्मक, आंग्ले सिम्बॉलिक, स्वमातृभाषायां लिखन्तु। पृष्ठसंख्या 89। अत्र पुनः पञ्चकोष्ठाः सन्ति। प्रथमे शब्दः, द्वितीये अर्थः, तृतीये हिंदी, चतुर्थे इंग्लिश, पंचमे मातृभाषया अर्थं लिखत इति अस्ति। सर्वादौ शब्दः साम्यात्, अर्थः सादृश्यात्, हिंदी समानता के कारण, इंग्लिश बिकॉज ऑफ सिमिलरिटी, स्वमातृभाषायां लिखन्तु। शब्दः उक्तोपाधिना, अर्थः उक्तेन नाम्ना, हिंदी दिए हुए नाम से, इंग्लिश बाय द गिवन नेम, स्वमातृभाषायां लिखन्तु। क्षेत्रपरिमाणैः, अर्थः क्षेत्रफलस्य परिमाणेन, हिन्द्यां क्षेत्रफल के नाप से, आंग्ले बाय एक्सटेंड ऑफ एरिया, स्वमातृभाषायां लिखन्तु। शब्दः गुणगौरवदृष्ट्या, अर्थः गुणस्य गौरवस्य च दृष्ट्या, हिन्द्यां गुण एवं गौरव की दृष्टि से, आंग्ले इन टर्म्स ऑफ वर्च्यूज एंड ग्लोरी, स्वमातृभाषायां लिखन्तु। शब्दः बृहत्तराणि, अर्थः विशालानि, हिन्द्यां बहुत बड़े, आंग्ले वेरी सिग्निफिकेंट, स्वमातृभाषायां लिखन्तु। शब्दः स्वाधीनाः, अर्थः स्वतन्त्राः, हिन्द्यां स्वतन्त्र, आंग्ले इंडिपेंडेंट, स्वमातृभाषायां लिखन्तु। स्वायत्तीकृताः, अधीनीकृताः, अपने अधीन किए गए, आंग्ले कैप्चर्ड, ऑटोनोमस, स्वमातृभाषायां लिखन्तु। शब्दः प्राकृतिकसम्पद्भिः, अर्थः प्रकृति जात विभवैः, हिन्द्यां प्राकृतिक संपदाओं से, आंग्ले विथ रिच नेचुरल रिसोर्सेस, स्वमातृभाषायां लिखन्तु। शब्दः पुष्पस्तबकसदृशानि, अर्थः पुष्पपुञ्जसमानानि, हिन्द्यां पुष्पगुच्छ के समान, आंग्ले लाइक फ्लावर बुके। शब्दः सावहितमनसा, अर्थः सावधानमनसा, हिन्द्यां ध्यानपूर्वक, आंग्ले विथ अटेंशन, स्वमातृभाषायां लिखन्तु। शब्दः ऊर्जस्विनः, अर्थः ऊर्जायुक्ताः, हिन्द्यां शक्तिशाली, आंग्ले एनर्जेटिक, स्वमातृभाषायां लिखन्तु। शब्दः पर्वपरम्पराभिः, अर्थः
उत्सव परंपराभिः। हिंदियां उत्सवों की परंपरा से, आंग्ले बाय द फेस्टिव ट्रेडिशन। स्वमातृभाषायां लिखन्तु। शब्दः परिपूरिताः, अर्थः परिपूर्णाः। हिंदियां भरपूर, आंग्ले फुल ऑफ। स्वमातृभाषायां लिखन्तु। शब्दः स्वलीला कलाभिः, अर्थः निज केली कलाभिः। हिंदियां अपनी लीलाओं से, आंग्ले बाय ओन अम्यूजमेंट्स एंड पास्ट टाइम्स। स्वमातृभाषायां लिखन्तु। शब्दः निष्णाताः, अर्थः पारंगताः। हिंदियां निपुण, आंग्ले एक्सपर्ट्स, मास्टर। स्वमातृभाषायां लिखन्तु। शब्दः वंशवृक्षाणाम्, अर्थः वंशपादपानां। हिंदियां बांस के वृक्षों के, आंग्ले ऑफ बैम्बू ट्रीज। स्वमातृभाषायां लिखन्तु। शब्दः बह्वाकर्षकः, अर्थः अत्याकर्षकः। हिंदियां अत्यधिक आकर्षक, आंग्ले वेरी अट्रैक्टिव। स्वमातृभाषायां लिखन्तु। पृष्ठसंख्या 90। अत्र इदम् अवधेयं। दशदिशः पूर्वाग्नेयी दक्षिणा च नैऋती पश्चिमा तथा वायवी चैत्तरैशानी ऊर्ध्वाचाधो दिशो दश। अर्थः पूर्वा ईस्ट, दक्षिणा साउथ, पश्चिमा वेस्ट, उत्तरा नॉर्थ, ऊर्ध्वा अप हाई, आग्नेयी साउथ ईस्ट, नैऋती साउथ वेस्ट, वायवी नॉर्थ वेस्ट, ईशानी नॉर्थ ईस्ट, अधः डाउन लो। अत्र श्लोकस्य वामतः कश्चन पुरुषः स्वपारम्परिकवेशभूषायाम् अस्ति, तथा च अपर दक्षिणतः काचित् महिला, सा अपि स्वपारम्परिकवेशभूषायाम् अस्ति। अभ्यासात् जायते सिद्धिः। प्रथमः अधोलिखितानां प्रश्नानाम् एकपदेन उत्तरं लिखत। क अस्माकं देशे कति राज्यानि सन्ति? रिक्तस्थानं पूरयन्तु। ख प्राचीनेतिहासे का स्वाधीनाः आसन्? रिक्तस्थानं पूरयन्तु। ग केषां समवायः सप्तभगिन्यः इति कथ्यते? रिक्तस्थानं पूरयन्तु। घ अस्माकं देशे कति केन्द्रशासितप्रदेशाः सन्ति? रिक्तस्थानं पूरयन्तु। ङ सप्तभगिनी प्रदेशे कः उद्योगः सर्वप्रमुखः? रिक्तस्थानं पूरयन्तु। द्वितीयः प्रश्नः अधोलिखितानां प्रश्नानां पूर्णवाक्येन उत्तरं लिखत। क भ्रातृसहित भगिनी सप्तके कानि राज्यानि सन्ति? रिक्तस्थानं पूरयन्तु। ख इमानि राज्यानि सप्तभगिन्यः इति किमर्थं कथ्यन्ते? रिक्तस्थानं पूरयन्तु। ग ईशान्यकोणप्रदेशेषु के निवसन्ति? रिक्तस्थानं पूरयन्तु। घ पूर्वोत्तरप्रादेशिकाः केषु निष्णाताः सन्ति? रिक्तस्थानं पूरयन्तु। ङ वंशवृक्षवस्तूनाम् उपयोगः कुत्र क्रियते? रिक्तस्थानं पूरयन्तु। पृष्ठसंख्या 91। तृतीयः प्रश्नः अधोलिखितेषु पदेषु प्रकृतिप्रत्ययविभागं कुरुत। यथा गन्तुं, गम तुमुन्। यथा गन्तुं गम प्रकृतिः, तुमुन् प्रत्ययः। तथैव ज्ञातुं कः का प्रकृतिः? ज्ञातुं का प्रकृतिः? कः प्रत्ययः? विश्रुतः का प्रकृतिः? कः प्रत्ययः? अतिरिच्य का प्रकृतिः? कः च प्रत्ययः? पठनीयं का प्रकृतिः? कः च प्रत्ययः? चतुर्थः प्रश्नः रेखाङ्कितं पदम् आधृत्य प्रश्ननिर्माणं कुरुत। क वयं स्वदेशस्य राज्यानां विषये ज्ञातुमिच्छामः। अत्र रेखाङ्कितमस्ति स्वदेशस्य। ख सप्तभगिन्यः प्राचीनेतिहासे प्रायः स्वाधीनाः एव दृष्टाः। अत्र रेखाङ्कितमस्ति सप्तभगिन्यः। ग प्रदेशेऽस्मिन् हस्तशिल्पानां बाहुल्यं वर्तते। अत्र रेखाङ्कितमस्ति हस्तशिल्पानां। घ
एतानि राज्यानि तु भ्रमणार्थं स्वर्गसदृशानि। अत्र रेखाङ्कितमस्ति स्वर्गसदृशानि। पञ्चमः प्रश्नः। यथा निर्देशम् उत्तरत। क महोदय, मम भगिनी कथयति, अत्र मम इति सर्वनामपदं कस्मै प्रयुक्तं? रिक्तस्थानं पूरयतु। ख सामाजिक-सांस्कृतिकपरिदृश्यानां साम्यात् इमानि उक्तोपाधिना प्रथितानि। अस्मिन् वाक्ये प्रथितानि इति क्रियापदस्य कर्तृपदं किम्? रिक्तस्थानं पूरयत। ग एतेषां राज्यानां पुनः सङ्घटनं विहितम्। अत्र सङ्घटनमिति कर्तृपदस्य क्रियापदं किम्? रिक्तस्थानं पूरयत। घ अत्र वंशवृक्षाणां प्राचुर्यं विद्यते। अस्मात् वाक्यात् अल्पता इति पदस्य विपरीतार्थकः पदं चित्वा लिखत। रिक्तस्थानं पूरयतु। ग क्षेत्रपरिमाणैः इमानि लघूनि वर्तन्ते। अस्मिन् वाक्ये सन्ति इति क्रियापदस्य किं समानार्थकं पदं प्रयुक्तं? रिक्तस्थानं पूरयतु। अधः शब्दजालं प्रदत्तम् अस्ति। अस्मिन् उपरितः अधः वामतः दक्षिणं चेति आधारं कृत्वा सार्थकशब्दान् रेखाङ्कयत। वर्गचित्रजालम् अत्र लिखितमस्ति ज न जा तिः म त्रि ख सि च अ र सि णि पु न ग भ्र ता स कि पु रा ज्य नि मि जो र मह र सं स्कृ तिः पु र्वो त र म दे श स्य ब स त भ गि न्यः ग रो प्र कृ ति कः वं श वृक्षः भ गि नि अ रु ण च लः भ्र ता मे घ ल यः ध मे न ग लै ण्डं ब ह व ह जोः। अत्र वर्गजालस्य पृष्ठतः 4 छात्राः पश्यन्तः सन्ति। पृष्ठसङ्ख्या 93। सप्तमः प्रश्नः। पट्टिकातः पदानि चित्वा रिक्तस्थानानि पूरयत। पट्टिकायां सन्ति सिक्किमः, पूर्वोत्तरराज्यानि 28, स्वदेशस्य राज्यानाम् अरुणाचलप्रदेशः, असमः, मणिपुरं, मिजोरमः, मेघालयः, नागालैण्डं, त्रिपुरा जनजातिः प्राचुर्यम्। क छात्राः अद्य रिक्तस्थानं विषये ज्ञातुमिच्छन्ति। रिक्तस्थानं पूरयन्तु। ख अस्माकं देशे रिक्तस्थानं राज्यानि तथा 8 केन्द्रशासितप्रदेशाः सन्ति। रिक्तस्थानं पूरयन्तु। सप्तभगिन्यः एकः भ्राता च इति रिक्तस्थानं कथ्यन्ते। रिक्तस्थानं पूरयन्तु। सप्तभगिन्यः इत्युक्तानि राज्यानि रिक्तस्थानानि। रिक्तस्थानानि पूरयन्तु। ङ प्रदेशेऽस्मिन् रिक्तस्थानं बाहुल्यम् अस्ति। रिक्तस्थानं पूरयन्तु। छ पूर्वोत्तरराज्येषु वंशवृक्षाणां रिक्तस्थानं विद्यते। रिक्तस्थानं पूरयन्तु। अष्टमः प्रश्नः। भिन्नप्राकृतिकं पदं चिनुत। क गच्छति, पठति, धावति, अहसत्, क्रीडति। रिक्तस्थानं पूरयन्तु। ख छात्रः, सेवकः, शिक्षकः, लेखिका, क्रीडकः। रिक्तस्थानं पूरयन्तु। ग पत्रं, मित्रं, पुष्पम्, आम्रः, फलं। रिक्तस्थानं पूरयन्तु। घ व्याघ्रः, भल्लूकः, गजः, कपोतः, शाखा, वृषभः, सिंहः। रिक्तस्थानं पूरयन्तु। ङ
पृथिवी, वसुन्धरा, धरित्री, यानं, वसुधा रिक्तस्थानं पूरयन्तु। पृष्ठसङ्ख्या 94। विशेष्यविशेषणानाम् उचितं मेलनं कुरुत। विशेषपदानि अयं संस्कृतिविशिष्टायां महत्त्वाधायिनी प्राचीने एकः। विशेष्यपदानि संस्कृतेः इतिहासे प्रदेशः समवायः भारतभूमौ योग्यताविस्तारः। पत्काई इति भारतस्य पूर्वोत्तरभागे वर्मादेशेन सह सीमावर्तिक्षेत्रे स्थिता पर्वतशृङ्खला अस्ति। बराकनदी भारतस्य मणिपुरं, नागालैण्डं, मिजोरमः, असमः चेति राज्येषु एवञ्च बाङ्ग्लादेशे वहन्ती 100 किमी दीर्घा नदी अस्ति। गारोपर्वतः, खासीपर्वतः, जयन्तियापर्वतः च उत्तरपूर्वीयपीठस्थले स्थिताः 3 पर्वतशृङ्खलाः सन्ति। मेघालयपीठस्थले कृष्णहीरकः कोष्ठके कोयला, लौह अयस्कः, सिलिमेनाइटः, क्षारशिला, यूरेनियम् इत्यादयः खनिजसम्पदः प्रचुरं विद्यते। सप्तभगिन्यन्तर्गतप्रदेशानाम् उल्लेखः महाभारतं, रामायणं, पुराणानि इति प्राचीनग्रन्थेषु अपि उपलभ्यते। अत्र पुनः सारणी अस्ति। सारण्यां लिखितमस्ति क्रमसङ्ख्या, राज्यं, राजधानिः, राजभाषा, अन्याः भाषाः। स्रोतांसि प्रथमः अरुणाचलप्रदेशः, राजधानी इटानगरं, राजभाषा आङ्ग्लभाषा। अन्याः भाषाः न्यीशी, दाफला, मिजी, गल्लोगः, वंछो, तागिनः, हिल्मिरी, मोहपा, नाक्टी, आकः, तांसा, खम्ती इत्यादयः। श्रोतं विहितमस्ति। द्वितीयः असमः, राजधानी दिसपुरं, राजभाषा असमिया, बङ्ग्ला, बोडो, आङ्ग्लभाषा च। अन्याः भाषाः बङ्ग्ला, डिमासा, मिसिङ्गः, कार्वी, रम्भा, तिनुआ, ताइफाके, ताई एतो, ताई, खम्ती। श्रोतं विहितमस्ति। तृतीयः राज्यं मणिपुरं, राजधानी इम्फालः, राजभाषा मणिपुरी। अन्याः भाषाः तङ्गखुलः, हम्मरः, पैते, लुशाई, थादौ, कुकी। श्रोतं विहितमस्ति। राज्यं मेघालयः, राजधानी शिलाङ्गः, राजभाषा खासी, पुआरः, गारो, आङ्ग्लभाषा च। अन्याः भाषाः अवेङ्गः, रेङ्घावा, अलोङ्गः, अकरवे, अल्वेवा कोष्ठके, मच्ची, दू अलः, उइबोक्, चिसकः, मेगामः, लिङ्गोजमः वा, रुगा, गाओ, गञ्चिङ्गः, पुआन्, पुआन् ख्यानिरां, भोई पुआई च वारः। स्रोतं विहितमस्ति। पञ्चमः राज्यं मिजोरमः, राजधानी आइजोलः, राजभाषा मिजो, आङ्ग्लभाषा च। अन्याः भाषाः असो, छो, हलमः, हिनारः, लाई, लुसेई, मारा, मियुखुमी, पैते, थाडो, कुकी च। स्रोतं विहितमस्ति। षष्ठः नागालैण्डं, कोहिमा, राजधानी, राजभाषा आङ्ग्लभाषा। अन्याः भाषाः नागामी, असमिया, बङ्ग्ला च। स्रोतं विहितमस्ति। सप्तमः त्रिपुरा, राजधानी अगरतला, राजभाषा आङ्ग्लभाषा, बङ्ग्ला च। अन्याः भाषाः कक्बरकः, त्रिपुरी, वा, हलं, रङ्खालः, चकमा च। स्रोतं विहितमस्ति। अष्टमः सिक्किमः, राजधानी गङ्गोटः, राजभाषा आङ्ग्लभाषा। अन्याः भाषाः नेपाली, भूतिया, लेप्चा, लिम्बू, नेवारी, राय, गुरुङ्, मंगाई, शेर्पा, तामाङ्गः, सुनवरः च। स्रोतं विहितमस्ति। सप्तभगिन्यः इति प्रथितः राज्यसमूहः प्राकृतिकसौन्दर्येण अतिविशिष्टः,
प्रत्येकं राज्यस्य अपि स्वकीयं महत्त्वमस्ति। भारते अरुणाचलप्रदेशे सूर्यस्य अरुणोदयः सर्वप्रथमं भवति, अतः अरुणाचलः। अत्र तादृशः प्रदेशः अपि अस्ति यत् आवर्षं हिमपातः भवति। असमराज्यं पूर्वं कामरूपमिति नाम्ना प्रसिद्धम्। अस्मिन् खनिजम्, इन्धनतैलम्, इन्धनानिलः, CNG कोष्टके च प्रचुरमात्रया दृश्यते। लोके बृहत्तमः रमणीयः नदीद्वीपः माजुली असमे ब्रह्मपुत्रनदे स्थितः अस्ति। मणिपुरस्य उल्लेखः तु महाभारतादिग्रन्थेषु अपि लभ्यते। अत्र सम्पूर्णे विश्वे एकमात्रं राष्ट्रियं प्लवमानम् उद्यानम् अस्ति। इदं लोकटकसरोवर प्लवते। मिजोरं, सिक्किं, मेघालय, त्रिपुरा राज्यानामपि सन्ति वैशिष्ट्यानि। पृष्ठसङ्ख्या 96। पृष्ठसङ्ख्या 96 परियोजनाकार्यं। प्रथमं पश्यत कोणमैशान्यं भारतस्य मनोहरम् इति पाठस्य सन्दर्भे भित्तिपत्रे उत्तरपूर्वराज्यानां पृथक् पृथक् मानचित्रं प्रदर्शयत। संस्कृतभाषया कस्यापि राज्यस्य पञ्चवाक्यैः विवरणं लिखत। उदाहरणं नागालैण्डं होर्न्बिल् महोत्सवः अत्र प्रसिद्धः। रिक्तस्थानं पूरयन्तु। द्वितीयम्, अत्र नागालैण्ड् राज्यस्य मानचित्रं पश्यन्तु। अत्र विभिन्नजिलाः सन्ति। अत्र नागालैण्ड् राज्यस्य मानचित्रं विहितमस्ति। मानचित्रे नागालैण्ड् इत्यस्य विविधजिल्लाः सन्ति। नागालैण्ड् इत्यस्य सीमाक्षेत्रे असमः, अरुणाचलप्रदेशः, म्यामार्, मणिपुर् इति राज्यानि सन्ति। द्वितीयं, पूर्वोत्तरराज्यानां पर्यटनस्थलानां नामानि लिखित्वा तेषां संक्षिप्तं वर्णनं कुरुत। उदाहरणं राज्यम् असमः, नाम काजीरङ्गा राष्ट्रियम् अभयारण्यं। वर्णनम् अत्र एकशृङ्गगजाः दृश्यन्ते। एतत् यूनेस्को विश्वप्रत्नकीर्तिस्थलमस्ति। तृतीयं, विद्यालये उत्तरपूर्वसंस्कृतिदिवसः कोष्ठके एकः विशेषदिवसः आयोजनीयः। छात्राः विविधराज्यानां परिधानं, नृत्यं, भोजनं, वेशभूषां च प्रस्तुवन्तु। सम्पूर्णः कार्यक्रमः संस्कृतसंवादमाध्यमेन एव करणीयः इति अष्टमः अध्यायः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकं। वाचनस्वरः प्रसीदरञ्जनमेहरः। ध्वन्याङ्कनं मोहम्मद् फैजान् खान्। निर्माणसहयोगः कुसुमलता। निर्देशनं तथा निर्माणं विमलेशचौधरी। एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।